ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच श्रीभगवानुवाच मय्यासक्तमनः पार्थ मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु। यथा ज्ञास्यसि तच्छृणु। ज्ञानन्तेऽहं सविज्ञानम् ज्ञानन्तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। इदं वक्ष्याम्यशेषतः। यज्ज्ञात्वा नेह भूयोऽन्यज् यज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यते। ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये। कश्चिद्यतति सिद्धये। यततामपि सिद्धानां यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा। भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्याम् अपरेयमितस्त्वन्याम् प्रकृतिं विद्धि मे पराम्। प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो जीवभूतां महाबाहो ययेदन्धार्यते जगत्। ययेदन्धार्यते जगत्।